देवी नारायणीयं दशकम् 18। सूर्यान्वये दाशरथी रमेशो रामाभिदो भूद्भरतोत जातः ज्येष्ठानुवर्ती खलु लक्ष्मणश्च शत्रुघ्ननामापि जगद्विधात्री विमातृवाक्योजितराज्यभोगो रामस्य सीता सह लक्ष्मणश्च चरञ्जटावल्कलवानरण्ये गोदावरीतीरमवापदेवी तं वञ्चयन् रावणयेत्यमायी जहार सीतां यतिरूपधारी रामस्य पत्नी विरहातुरस्य श्रुत्वा विलापं वनमप्यरोदीत् श्रीनारदोऽभ्येत्य जगाद रामं किं रोदिषि प्राकृतमर्त्यतुल्यः त्वं रावणं हन्तुमिहावतीर्णः हरिः कथं विस्मरसीदमार्य कृते युगे वेदवतीति कन्या हरिं श्रुतिज्ञापतिमाप्तुमैच्छत् सा पुष्करद्वीपगता तदर्थम् एकाकिनी तीव्रतपश्चकार श्रुता तया भूतशरीरि वाक्ते हरिपतिर्भाविनि जन्मनि स्यात् निशम्य तद्हृष्टमनास्तथैव कृत्वा तपस्तत्र निनाय कालम् तां रावणः कामशरार्दितः चकर्ष सा च स्तवनेन देवीं प्रसाद्य कोपारुणलोचनाभ्यां निरीक्षतं निश्चलमाततान शशापतं च त्वमरे मदर्थे स बान्धवो राक्षसनंक्षसीति स्वं कौणपस्पृष्टम् अशुद्धदेहं योगेन सद्यो विजहौसती सा जाता पुनः सा मिथिलेशकन्या काले हरिं त्वां पतिमापदैवात् सहन्यतां सत्वरमाशरेन्द्रः तन्नाशकालस्तु समागतश्च तदर्थमाराधय लोकनाथां नवाहयज्ञेन कृतोपवासः प्रसाद्यतामेव सुरानराश्च कामान् लभन्ते शुभमेव ते स्यात् इत्यूचिवांसं मुनिमेव राम आचार्यमाकल्प्य स लक्ष्मणस्त्वां सम्पूज्य सुस्मेरमुखीं व्रतान्ते सिंहादिरूढां च पुरो ददर्श भक्त्या नतं तं धृतमातराम हरिस्त्वमंशेन मदाज्ञयैव जातो नरत्वेन दशास्य हत्यै ददामि तच्छक्तिमहं तवेह श्रुत्वा तवोक्तिं स हनूमदाद्यैः साकं कपीन्द्रैः कृतसेतुबन्धः लङ्कां प्रविष्टो हतरावणाद्यः पुरीम् अयोध्यामगमत्स सीतः हा देवि भक्तिर्न हि मे गुरुश्च न चैव वस्तुग्रहणे पटुत्वं सत्सङ्गतिश्चापि न ते पतन्तु कृपाकटाक्षा मयि ते नमोऽस्तु रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तु ते
जय आदि पराशक्ति की जय। देवी नारायणीयं दशकं 19। पुराधरा दुर्जनभारदीन समं सुरभ्या विबुधैश्च देवी विधिं समेत्य स्वदशामुवाच स चानयत् क्षीरपयोनिधिं तान् स्तुतो हरिपद्मभवेन सर्वं ज्ञात्वा किलान् साञ्जलिबन्धमाह ब्रह्मन् सुरानैव वयं स्वतन्त्र दैवं बलीय किमहं करोमि दैवेन नीतः खलु मत्स्य कूर्मकोलादिजन्मान् यवशोऽहमाप्तः नृसिंहभावात् अतिभीकरत्वं हयाननत्वात् परिहस्यतां च जातः पुनर्दाशरथिश्च दुःखाद् दुःखं गतोऽहं विपिनान्तचारी राज्यं च नष्टं दहिता हृदा मे पिता मृतोः प्लवगा सहायाः कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा दुष्ट अपवादेन पतिव्रतां तां विहाय दुर्यशसाभिषिक्तः यदि स्वतन्त्रोऽस्मि ममैव मार्तिः न स्याद्वयं कर्मकलापबद्धाः सदापि मायावशगास्ततोऽत्र मायाधिनाथं शरणं व्रजामः इतीरितैर्भक्तिविनम्रशीर्षैः निमीलिताक्षैर्विबुधैः स्मृता त्वं प्रभातसन्ध्येव जपासुमाङ्गी तमोनिहन्त्री च पुरस्थितात् जाने दशाम्बो वसुदेवपुत्रो भूत्वा हरिर्दुष्टजनानिहन्ता तदर्थशक्तिरहमस्य दद्याम् अंशेन जायेय च नन्दपुत्री यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवादयिता समेताः जायेध्वमूर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोदधात् विचित्रदुष्टासुरभावभारनिपीडितं मे हृदयं महेशी अत्रावतीर्येदम् अपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदि पराशक्ति की जय। देवी नारायणीयं दशकं 20। अथ उरुपुण्ये मथुरापुरे तु विभूषिते मौक्तिकमालिकाभिः श्रीदेवकी शौरिविवाहरङ्गे सर्वैः श्रुतं व्योमवचस्फुटादम् अवेहि भो देवकनन्दनायाः सुतोष्टमकं स तवान्तकस्यात्
श्रुत्वेति तां हन्तुमसिं ददानः कंसो निरुद्धो वसुदेवमुख्यैः अताह शौरे शृणु कंसपुत्रान् ददामि ते शपथं करोमि एतद्वचो मे व्यभिचर्यते चेन मत्पूर्वजाता नरके पतन्तु श्रद्धाय शौरेर्वचनं प्रशान्तः तां देवकीं भोजपतिर्मुमोच सर्वे चतुष्टा यदवो नगर्यां तौ दम्पती च ऊषतुरात्तमोदं काले सती पुत्रमसूततातः कंसाय निःशङ्कमदात्सुतं स्वं हन्तानमेयं शिशुरित्युदीर्य तं प्रत्यदात् भोजपतिश्च तस्मै अताशुभूभारविनाशनाख्य त्वर्नाटकप्रेक्षणकौतुकेन श्रीनारदः सर्वविदेत्य कंसम् अदृश्यहासं सकलं जगाद त्वं भूपदैत्यः खलु कालनेमिः जगत्प्रसिद्धो हरिणागतश्च ततोऽत्र जातोऽसि सुराघरिश्च त्वां हन्तुमिच्छन्ति अधुनापि शत्रुं देवास्तदर्धं नररूपिणोऽत्र व्रजे च जाता वसुदेवमुख्याः नन्दादयश्च त्रिदशायिमेन विसृम्भणीया न च बान्धवास्ते त्वं व्योमवाणीं स्मरदेव कस्य पुत्र्या सुतेषु अष्टमतां गतः सन् स त्वां निहन्ता हरिरेव शत्रुः अल्पोऽपि नोपेक्षयितीर्यते हि सर्वात्मजानां नृपमेलने स्याः सर्वेष्टमास्युः प्रथमे च सर्वे मायाविनं विद्धि हरिं सदेति गते मुनौ क्रोधमियाय कंसः स देवकी सूनुमरं जगान कारागृहे तां पतिमप्यबध्नात् तयोः सुतान् षट् खलु जातमात्रान् हत्वा कृतं स्वं हितमेव मेने कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापं करवाणि देवी ममास्तु सत्कर्मरतिप्रियस्ते भवानि भक्तं कुरु मां नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। देवी नारायणीयं दशकं 21। सर्वेऽपि जीवा निजकर्मबद्धा एते षडासन् द्रुहिणस्य पौत्राः तन्निन्दया दैत्यकुले प्रजाताः पुनश्च शप्त जनकेन दैवात् तेनैव ते शौरिसुतत्वमाप्ताः हताश्च कंसेन तु जातमात्राः श्रीनारदेन ऋषिवरेण देवी ज्ञातं पुरावर्तमिदं समस्तं प्राग्दम्पती च अतिथिकश्यपौः स्वकर्मदोषेण पुनश्च जातौ तौ देवकीशूरसुतौ स्वपुत्रनाशादिभिर्दुःखमवापतुश्च त्वं देवकी सप्तमगर्भतो वै गृह्णन्त्यनन्तांश शिशुं स्वशक्त्या निवेश रोहिण्युदरे धरण्यां मर्त्यो भवेत्यच्युतमादिशश्च प्राकर्मदोषात् स सुहृन्मघो नः क्रुद्धेन शब्दो भृगुणा मुरारिः दयार्हसंसारि दशामवाप्स्यन् हा देवकी गर्भमता विवेश पूर्णे तु गर्भे हरिरर्धरात्रे कारागृहे देवकनन्दनायाः जग्ने सुतेषु अष्टमतामवाप्तः
शौरिर्विमुक्तो निगडैश्च बन्धात् व्योमोतवाक्येन तवैव बालं गृह्णन् न दृष्टः खलु गेहपालैः निद्रां गतैस्त्वद्विवृतेन शौरिः द्वारेण यातो बहिराततोषं त्वं स्वेच्छया गोपकुले यशोदानन्दात्मजा स्वापितजीवजाले अजायथा भक्तजनार्तिहन्त्री सर्वं नियन्त्री सकलार्थदात्री या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः तव प्रभावाद् वसुदेव एको गच्छन्न भीतो यमुनामयत्नं तीत्वा नदीं गोकुलमाप तत्र दास्याकरे स्वं तनयं ददौ च तयैव दत्तामतबालिकां त्वाम् आदाय शीघ्रं स ततो निवृत्तः कारागृहं प्राप्य ददौ प्रियायै स चाभवत्पूर्ववदेव बद्धः त्वत्रोदनोत्थापितगेहपालैः निवेदितो भोजपतिः समेत्य त्वां पादयुग्मग्रहणेन कुर्वन् अध शिरस्कां निरगात् गृहान्तात् सपोतयामास शिलातले त्वां सद्यः समुत्पत्य करादमुष्य दिवि स्थिता शङ्खगदाधिहस्ता सुरैस्तुता स्मेरमुखी त्वमात वधेन किं मे तव कंसजातः तवान्तकः क्वाप्यविदूरदेशे मादृह्यतां साधुजनो हितं स्वं विचिन्तयेत्युक्तवती तिरोभूः स भोजराट् स्वान्तकनाशनाय सर्वान् शिशून् हन्तुमरं बलिष्ठान् वत्सागमुख्यान् असुरान् नियुज्य कृतार्थमात्मान् ममन्यतोचैः कंसोऽस्ति मे चेतसि कामलोभक्रोधादिमन्त्री प्रवरैः समेतः सद्भावहन्ता खलु नन्दपुत्री तं नाशयत्वच्चरणं नमामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।